अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीवेङ्कटेशङ्करिशैलनाथं श्रीदेवराजं घटिकाग्रसिंहं कृष्णेन साकं यतिराजमीडे स्वप्ने च दृष्टान् मम देशिकेन्द्रान् यतीश्वरं प्रणम्याहं वेदान्तार्यं महागुरुं करोमि पादबोधार्थं यतीन्द्रमरुदीपिकायां द्वितीयोऽवतारः तत्र अनुमानस्य भेदविचारः। तदेतदनुमानं स्वार्थं परार्थं चेति द्विधा विभज्य केचिदाहुः। सर्वेषामेव अनुमानानां स्वप्रतिसन्धानादिबलेन प्रवृत्ततया स्वव्यवहारमात्रहेतुत्वमिति स्वार्थानुमानमेव इति अपरे। अनुमानं द्विविधं स्वार्थं परार्थं चेति इत्येवं रूपेण नैयायिकाः अनुमानस्य द्वैविध्यं प्रदर्शयन्ति। स्वार्थं स्वानुमिति हेतुः, परार्थं परप्रतिपत्ति हेतुः। परार्थानुमाने पञ्च अवयवाः भवन्ति। स्वार्थानुमाने स्वयं प्रतिपत्तिं प्राप्नोति। स्पष्टरूपेण शब्दादेव अवगम्यते अर्थः नाम प्रयोजनं। यत्र अर्थः प्रयोजनं स्वस्मै भवति तत् स्वार्थानुमानं। यत्र अर्थः प्रयोजनं परस्मै भवति तत् परार्थानुमानं। प्रयोजनं कस्मै भवति इत्यर्थः, बोधः कस्मै भवति तदाधारेण अत्र निश्चीयते। परन्तु विवेकदृष्ट्या विवेचन आधारेण परामर्शेण वयम् आलोकयामः चेत् सर्वं स्वार्थमेव, स्वस्मै एव भवति। परः अपि यदि इच्छति तर्हि एव खलु तत्कृते बोधो भवति। एषः प्रयोगं कुर्यात् तत्कृते बोधो भवतु इति। परन्तु प्रयुक्तानां वाक्यानाम् आधारेण यदि सः इच्छति प्रवृत्तो भवति तदानीमेव तत्कृते बोधो भवति। अतः सर्वं स्वार्थमेव, सर्वं स्वार्थानुमानमेव, सर्वं स्वार्थे समीहितम् इत्येवं रूपेणापि लौकिकम् एकं वाक्यं। वयमपि किमपि कार्यादिकं कुर्मः चेदपि स्वप्रयोजनं मनसि निधाय एव कुर्मः। एवं बोधः अपि स्वस्मै भवतु इति विचिन्त्यैव प्रवृत्तो भवति। अतः सर्वं स्वार्थानुमानमेव इति सिद्धान्तिनाम् अभिप्रैतिः। तदेव स्पष्टयन्ति अत्र। सर्वेषामेव अनुमानानां स्वप्रतिसन्धानादिबलेन स्वयं यदि प्रतिसन्धानं नाम वह्नेः अनुमित्यात्मकं ज्ञानं प्राप्तुम् अनुसन्धानादिकं करोति तदानीमेव सः अवाप्तुं शक्नोति। अन्यथा अनुमितिविषये दीर्घं व्याख्यानं करोति चेदपि तत्कृते बोधो न भवति। मया उपपादितं वाक्यम् अनुसृत्य यदि भवान् अनुसन्धानपूर्वकम् अवगन्तुं प्रवृत्तो भवति तदानीमेव भवत्कृते अनुमितिः जायते। वह्निविषयक अनुमित्यात्मकं ज्ञानं जायते, अन्यथा तु न। अतः स्पष्टयति अत्र, पश्यन्तु। प्रतिसन्धानादिबलेन प्रवर्ततया स्वव्यवहारमात्रहेतुत्वं
इति स्वार्थानुमानमेव सर्वमपि परार्थानुमानम् इत्येवं रूपेण नास्ति परार्थानुमानमपि स्वार्थानुमानमेव इति सिद्धान्तिनाम् अस्माकम् अभिप्रायः। तथापि तत्र प्रतिज्ञादिवाक्यप्रयोगेण कथं स्वयं प्रतिसन्धानं करोति चेत् बोधो भवति इत्येतत्तु आलोकनीयम्। अतः तदनुमानबोधकवाक्यं स्वार्थं वा भवेत् परार्थं वा भवेत् उभयमपि स्वार्थमेव। तत्र अनुमानबोधकवाक्यं यद्वर्तते वाक्यप्रयोगेन बोधो भवति इति वदति। वाक्यप्रयोगम् अहं करोमि, प्रतिसन्धानं भवान् करोति चेदेव खलु बोधो भवति। अतः शाब्दबोधात् शब्दात् आगतः बोधः तेन भवान् प्रतिसन्धानं करोति तदानीं भवत्कृते बोधो भवति इत्यर्थः। एतत् तदनुमानबोधकवाक्यं प्रतिज्ञा हेतु उदाहरणोपनय निगमनानि पञ्चावयवाः इति ते वदन्ति। तदेव उपनयनिगमनरूप पञ्चावयवसंयुक्तम्। अनुमानबोधकं वाक्यं पञ्चावयवसंयुक्तं नाम पञ्चवाक्यसंयुक्तम् इत्यर्थः। अवयवाः अत्र वाक्यरूप अवयवाः, पञ्च अवयवाः नाम पञ्चवाक्यानि इत्यर्थः इति। तत्रापि सिद्धान्तिनाम् अस्माकं विभिन्नः एकः अभिप्रायः वर्तते, तदग्रे वक्ष्यति अत्रैव। तत्र साध्यवत्तया पक्षवचनं प्रतिज्ञा यथा पर्वतोऽग्निमानिति लिङ्गस्य वचनं हेतुः यथा धूमवत्वादिति व्याप्तिनिर्देशपूर्वकं दृष्टान्तवचनमुदाहरणं तद्विविधम् अन्वयव्यतिरेकिभेदात् यथा यो यो धूमवान् ससोऽग्निमान् यथा महानसः इत्यन्वयोदाहरणं योऽनग्निः स निर्धूमः यथा क्रदः इति व्यतिरेकोदाहरणं दृष्टान्तावमर्शनेन व्याप्ततया पक्षे हेतूपसंहारवाक्यमुपनयः सोऽपि द्विविधः अन्वयव्यतिरेकभेदात् तथा धूमवान् इत्यन्वय उपनयः अयञ्च न तथा निर्धूमः इति व्यतिरेकोपनयः हेतुपूर्वकं पक्षे साध्योपसंहारवाक्यं निगमनम् एतदपि द्विविधं तथैव यथा तस्मादसावग्निमान् इत्यन्वयेन निगमनं तस्मादयं निरग्निः न भवति इति व्यतिरेकेण निगमनम् इति अत्र द्विविधं तदनुमानबोधकं वाक्यं पञ्चवाक्यं प्रतिज्ञा हेतुः उदाहरणं निगमनं उपनयः निगमनम् इति प्रत्येकस्य कृते अवयवस्य कृते एकैकम् उदाहरणमपि दर्शयति। प्रायः अस्माभिः पूर्वमेव आलोकितं, तथापि एकवारं तस्य अनुसन्धानं कुर्मः चेत् तेन सह सम्बन्धम् अवाप्य शीघ्रं बोधं अवाप्तुं शक्नुमः। अत्र पर्वतो वह्निमान् इति प्रतिज्ञा। तत्र किं भवति? वह्निः साध्यः, साध्यरूपः वह्निः पर्वते वर्तते साध्यवत्वेन रूपेण पक्षज्ञानं, तदेव प्रतिज्ञा। पक्षः कः? पर्वतः। सः वह्निमान् इति चेत् साध्यवान् इत्यर्थः। साध्यवत्वेन रूपेण पक्षवचनमेव प्रतिज्ञा। साध्यवत्तया पक्षवचनं प्रतिज्ञा। यथा उदाहरणं पर्वतो वह्निमान् इति, तदेव प्रतिज्ञावचनं। पर्वतो वह्निमान् इति यदा वदति तदानीमेव कथम् इति जिज्ञासा उदेति। तदानीं हेतुवचनं धूमवत्वात्, धूमस्य सत्वादिति।
केवलं प्रतिज्ञावचनेन तत्कृते आशंका न भवति। प्रतिज्ञावचनश्रवणसमनन्तरं तत्कृते अनुसन्धानपरामर्शः भवति चेदेव तत्कृते भवति। अन्यथा बहवः पर्वतो वन्यमान् इति वदति चेत् एवं वा इति अङ्गीकृत्य गच्छन्ति, अग्रे सरन्ति, अथवा तद्विषये बोधम् अवाप्यापि तूष्णीं भवन्ति, आशङ्कामेव न प्रकाशयन्ति। कथं वन्यस्तु न दृश्यते खलु, कथं भवान् वन्यमान् इत्युक्तवान् इति आशङ्कामेव न प्रकाशयन्ति। यस्मै तत्र अन्वेषणप्रक्रिया जायते तदानीमेव सः परामर्शं कर्तुं प्रभवति। तदानीं स्वयं स्वप्रतिसन्धानेन तत्परामर्शार्थं प्रवृत्तो भूत्वा कथमिति जिज्ञासां करोति। तदानीं धूमवत्वादिति वक्ति इति वचनं हेतुवचनं तेन बोधं प्राप्नोति। तदेव इति हेतुवचनं धूमवत्वात् इति हेतुवचनं, तदेव लिङ्गं प्रतिज्ञा हेतुः इत्यर्थः। तत् केवलं हेतुवचनं न भवति, व्याप्तिनिर्देशपूर्वकं भवति। केवलं हेतुना तत्र वह्निः वर्तते इत्येवं रूपेण निर्णयो न भवति। सः हेतुः इत्येतदपि निर्णयो भवेत् खलु, तत् व्याप्त्या एव भवति। अतः व्याप्तिविशिष्टलिङ्गवचनं यत्र यत्र धूमः तत्र तत्र वह्निः यथा महानसम् इत्याकारकम् उदाहरणमपेक्षितं भवति। धूमः अस्ति इत्यनेनैव बोधो न भवति। धूमो अस्ति, परन्तु सः धूमः कथं लिङ्गं भवति, हेतुर्भवति इति चेत् तत् व्याप्त्या अन्यत्र उदाहरणे निश्चितं भवति। अतः तदुदाहरणमपि अपेक्षितं भवति। तदानीम् उदाहरणेन सह अत्र विद्यमानस्य हेतोः समन्वयं कृत्वा परामर्शं कृत्वा प्रतिसन्धानं कृत्वा एषः बोधम् अवाप्नोति इत्यर्थः। यत्र यत्र इति तत् दृष्टान्तवचनं तदेव इत्यर्थः। एवं दृष्टान्तवचनं यद्भवति तत् द्विविधं भवति, अन्वयदृष्टान्तः व्यतिरेकदृष्टान्तः इति। यतोहि व्याप्तिः द्विविधा अस्ति, अन्वयव्याप्तिः व्यतिरेकव्याप्तिः इति। अन्वयव्याप्तिः व्यतिरेकव्याप्तिः इति उभयमपि यस्य हेतोः सिद्ध्यति तत् अन्वयव्यतिरेकिलिङ्गम् इति पूर्वमेव उपपादितम्। अन्वयव्यतिरेकिलिङ्गम् इति चेत् अन्वयव्याप्तिः व्यतिरेकव्याप्तिः इति उभयं स्यात्, उभयव्याप्तिः स्यात्। उभयव्याप्तेः अपि उभयम् उदाहरणं स्यात्। तदानीम् अन्वयिलिङ्गं व्यतिरेकिलिङ्गम् इति उभयं भवति इत्यर्थः। तदानीं यत्र यत्र धूमः तत्र तत्र वह्निः इति अन्वयव्याप्तिः, तत्कृते उदाहरणं महानसः। यत्र यत्र वन्यभावः तत्र तत्र धूमाभावः इत्याकारिका व्याप्तिः, व्यतिरेकव्याप्तिः, साध्यमूलाव्याप्तिः, अभावरूपाव्याप्तिः, तत्कृते दृष्टान्तः जलहृदः यः पूर्वमेव अस्माभिः अवलोकितः। अतः अन्वयदृष्टान्तः व्यतिरेकदृष्टान्तः इत्येवं रूपेण उभयोः उभाभ्यामपि तन्निर्णयः भवति इत्यर्थः इति। नाम एतस्य प्रतिसन्धानकौशल्यमेव उभयविधव्याप्त्या भवति इत्यर्थः इति। अस्तु, व्याप्तिरपि अभूत्। व्याप्तिः दृष्टान्ते आलोकिता। दृष्टान्ते महानसे यस्य धूमस्य व्याप्तिः नियतिः अवगता तादृश एव धूमः अत्र वर्तते इति भवेत् खलु। नाम दृष्टान्तस्य दार्ष्टान्तिके योजना भवेत्। दृष्टान्तस्य प्रकृतस्थले तादृशः एव धूमः अत्र अस्ति, तदानीमेव तत्र वह्नेः साधयितुं शक्यते। अतः
अतः तत्तादृश एव धूमः अत्र अस्ति इति चेत् तदानीम् उपसमीपे नयति इति उपनयः उपनयवाक्यम् इत्येवं रूपेण उच्यते। तदेव अत्र वक्ति न पश्यतु सोऽपि द्विविधः अन्वयव्यतिरेकभेदात् सोऽपि इति चेत् उपनयोऽपि अन्वयोपनयः व्यतिरेकोपनयः इत्यर्थः। तथा पक्षे हेतूपसंहारवाक्यम् उपनयः हेतोः पक्षे उपसंहारः पक्षे योजना इत्यर्थः। तदपि द्विविधं भवति। तथा धूमवान् तथा नाम यथा महानसः तथा अयं धूमवान् कः पर्वतः। एवं तथा अयं जलह्रदः अपि निर्धूमः इति वक्तव्यं। व्यतिरेक उदाहरणस्य कृते व्यतिरेकव्याप्त्या ग्रहणं तत्। अतः तथा तदेव अस्ति पश्यतु तथा निर्धूमः अयञ्च न तथा निर्धूमः इति व्यतिरेकोपनयः। अयं च तथा निर्धूमः नास्ति। अयमिति चेत् पर्वतः तथा निर्धूमः नास्ति नाम यथा जलह्रदः निर्धूमः तथा निर्धूमः नास्ति धूमो अस्ति तर्हि तज्जनकः वह्निः तत्र भवेदेव इत्यर्थः अस्त्येव इत्यर्थः। एतादृश उपनये वाक्यस्य आधारेणापि सः प्रतिसन्धानं कृत्वा स्पष्टरूपेण विनिश्चित्य उपसंहारं करोति। तदुपसंहारवाक्यमेव निगमनं स्वयम् उपसंहारमपि प्राप्नोति उपसंहृतं ज्ञानमवाप्नोति। किमिति पर्वतम् अतः पर्वतो वह्निमान् तस्मात् अतः इति तस्मादेव कारणात् एवं रूपेण यद् प्रतिज्ञया हेत्वाधारेण दृष्टान्तं पुरस्कृत्य तादृशदाष्टान्तिकस्थानम् इदम् इत्येवं रूपेण विनिश्चित्य तदाधारेण तस्मादेव हेतोः अयं पर्वतः वह्निमान् तस्मात् तथेति निगमनम्। तस्मात् न तथा इत्यपि निगमनं व्यतिरेकनिगमनं तत् उभयं दर्शयति। अत्र हेतुपूर्वकं पक्षे उपसंहारवाक्यं निगमनं तस्मात् हेतुपूर्वकं तस्मादेव कारणात् हेतुपूर्वकम् एवं रूपेण विद्यमानत्वादेव हेतोः इति पक्षे पर्वते साध्यस्य वह्नेः उपसंहारः तस्मात् पर्वतः वह्निमान् इत्याकारकं ज्ञानम्। एतदपि द्विविधं तथैव नाम यथा उपनयवाक्यम् उपनयः द्विविधः तथा इत्यर्थः। अन्वयोपनयः व्यतिरेकोपनयः यथा तथा अन्वयनिगमनं व्यतिरेकनिगमनम् इत्येवं रूपेण। तस्मात् असौ अग्निमान् इति अन्वयेन निगमनं तस्मात् अयं निरग्निः न भवति इति व्यतिरेकनिगमनं। तस्मादेव कारणात् अयं पर्वतः निरग्निः न भवति। महाह्रदः निरग्निः भवति तत्र धूमस्यापि अविद्यमानत्वात् परन्तु एषः पर्वतः निरग्निः तथा न भवितुमर्हति अतः अयं वह्निमान् इत्यर्थः। इत्येवं रूपेण स्वप्रतिसन्धानबलेनैव एषः स्पष्टरूपेण एतादृशं ज्ञानं प्राप्नोति। अतः इदमनुमानं सर्वमपि स्वार्थमेव इति सिद्धान्तिनाम् अभिप्रायः। अतः आदावेव सः स्वार्थं परार्थम् इति द्विविधम् इति केचिदाहुः। केचित् इति शब्देन नैयायिकाः आहुः इत्यनेन अस्वारस्यं तैः उच्यते परन्तु तत् स्वरसं नास्ति स्वरस इव भाति। तेपि एष एव स्वरसः इत्येवं रूपेण उपपाद्य अस्मान् मूर्खान् भावयन्ति परन्तु एवं नास्ति। सः स्वरसः नास्ति सर्वोऽपि स्वार्थ एव। मत्कृते ज्ञानमेव न भवति चेत् भवान् कियद्वा वाक्यं प्रयोगं करोतु
तदानीमपि बोधो न भवति। भवति वाक्यप्रयोगस्य अपेक्षा अस्ति। भवान् करोति वाक्यप्रयोगं, भवता वाक्यप्रयोगः कृतः अनेन मत्कृते बोधः भवति, अतः परार्थः इति न वक्तव्यं। भवता वाक्यप्रयोगकरणेन मत्कृते शाब्दबोधः एव जायते। शाब्दबोधस्य आधारेण अहं यदा प्रतिसन्धानं करोमि, परामर्शपूर्वकं प्रतिसन्धानं करोमि, विवेचनपूर्वकं प्रतिसन्धानं कृत्वा अन्तः प्रविश्य अवगन्तुं प्रयते, तदानीमेव मत्कृते बोधो भवति। अतः सर्वोपि स्वार्थ एव इत्यर्थः इति। तथापि वाक्यप्रयोगस्य संख्या भवता पञ्चैव इति निर्णयः कृतः। पञ्चवाक्यानि, पञ्च अवयववाक्यानि, प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इत्येवं रूपेण। तत्रापि अस्मत्कृते विप्रतिपत्तिरस्ति सिद्धान्तिनां कृते। किमर्थम् इति चेत् अस्मत्कृते बोधः प्रतिसन्धानसामर्थ्यं भवद्वाक्यप्रयोगात् भवति, परन्तु भवद्वाक्यप्रयोगादिकं पञ्चैव भवितव्यम् इत्येवं रूपेण यो नियमः प्रोक्तः सः नाङ्गीक्रियते। यतोहि कश्चित् प्रतिभाशाली चेत् तत्कृते वाक्यद्वयमेव अलं, तेनैव सः सर्वम् अवगच्छति। बहूनां कृते अधिकं न वक्तव्यं। द्वारम् इति उच्यते चेदलं, न उच्यते केवलं पश्यामि चेत् मम दृष्टिः तदपि वक्रदृष्टिः किञ्चिदिव गच्छति चेदपि अलं सः अवगच्छति, गत्वा द्वारं पिधाय समायाति। यतोहि सः मेधावी, प्रतिभावान्। उत्तमधियः ये वर्तन्ते तेषां कृते अधिकवाक्यप्रयोगस्य अपेक्षा न भवति। मध्यमाः ये भवन्ति तेषां कृते अधिकमपेक्षितं, परन्तु तावन्न। परन्तु ये परम् अत्यन्तम् अनुत्तमाः, मूर्खस्वरूपाः, अल्पधियः वर्तन्ते, तत्तादृशानां कृते पञ्चैव इति किम्, उपदशवाक्यप्रयोगादिकमपि कर्तव्यं भवति। एकैकमेव वाक्यं द्वित्रिवारं प्रयोक्तव्यमपि आपतति। अतः तत्र अवयवसङ्ख्याविषये योऽयं नियमः पञ्चैव इत्येवं रूपेण उच्यते, तद्वयं नाङ्गीकुर्मः। यद्यपि केचन त्र्यवयववादिनः, केचन चतुरवयववादिनः, केचन षडवयववादिनः, अन्ये केचन उपदश अवयववादिनः अपि वर्तन्ते, परन्तु तत्तत् सिद्धान्ते संख्या नियता कृता। तत्तादृशनियतसंख्याविषयकः सिद्धान्तः अस्माभिः नाङ्गीक्रियते। मृदु मध्यम कठोरधियः ये वर्तन्ते, मन्दधियः ये वर्तन्ते, तत्तादृशानाम् आधारेण अवयवसङ्ख्याविषये एतत् अधिकन्यूनाधिकं न्यूनाधिक्यं तु भवत्येव इत्यर्थः। अतः तदपि अग्रे स्पष्टयति, तदेव उपपादयति अग्रे अपि। अत्रैव अस्ति खलु। एवं पञ्चावयववादिनो नैयायिकाः प्रतिज्ञा हेतु उदाहरण रूपत्रयवयववादिनो मीमांसकाः। प्रतिज्ञा हेतुः एवञ्च उपनयवाक्यम् उदाहरणमपि नापेक्षितम्। प्रतिज्ञा हेतु उदाहरणम् इत्येवं रूपेण अवयवत्रयम् उपनयोपि नापेक्षितः। उदाहरणमायाति चेत् उदाहरणस्य आधारेण एतत् ज्ञानं स्वयं प्राप्नोति। अतः अवयवत्रयमेव इति। उदाहरण उपनयरूप अवयवद्वयवादिनो सौगताः बौद्धाः। उदाहरणम् एवञ्च उपनयः अलम्। उदाहरणं लभ्यते चेत्
उदाहरणस्य अन्वयमत्र करोति चेत् बोधं प्राप्नोत्येव। अतः सौगताः बौद्धाः बुद्धिमेव प्रधानरूपेण उपादाय ये परं विवेचनं कुर्वन्ति ते बौद्धाः। तत्तादृशाः ते पूर्वपरम्परायामेव इंटेलेक्चुअलिस्ट इत्येवं रूपेण वक्तुं शक्यते। नैयायिकक्रमेण नैयायिकः यथा तर्कं योजयति तथा बौद्धाः अपि तर्कयोजने युक्तियोजने अत्यन्तं समर्थाः। अतः बौद्धतर्कः इत्येव प्रसिद्धः अपि। न्यायः अस्ति, तद्विना बौद्धानां कृतेपि एकः तर्कः अस्ति, सः बौद्धतर्कः इति प्रसिद्धः। युक्त्या अर्थतत्त्वस्य विवेचने ते अत्यन्तं कुशलाः। तेपि अवयवद्वयमेव अलम् इत्येवं रूपेण वदन्ति। अस्माकं तु अस्मद्दृष्ट्या भवन्तः पृच्छन्ति चेत् अवयवविषये तु नियमो नास्ति। अस्माकं तु अनियमः नियमो नास्ति अवयवसङ्ख्याविषये। कथमेवम् उच्यते इति चेत् क्वचित् पञ्चावयवाः, क्वचित् त्रयोवयवाः, क्वचित् द्वावेव अवयवौ। उदाहरण उपनयाभ्यां यथा सौगतैः उक्तं तद्वत् एव व्याप्ति पक्षधर्मतयोः सिद्धत्। किमपेक्षितं? व्याप्तिः अपेक्षिता, पक्षधर्मता अपेक्षिता। व्याप्तिः पक्षधर्मता आयाति चेत् परामर्शद्वारा अनुमतिं प्राप्नोति। अतः तत्र रूपद्वयम् अपेक्षितं। हेतोः यद् रूपद्वयं वर्तते तद्रूपद्वयम् अवगच्छति चेत् बोधं प्राप्नोति। अतः द्वावेव अवयवः, अवयवद्वयमेव। तत्कस्मै? योऽयं प्रतिभाशाली तत्कृते। अतः मेधावी यो अस्ति तत्। क्वचित् द्वावयवौ उदाहरण उपनयाभ्यामेव व्याप्तिपक्षधर्मतयोः सिद्धत्वात् तावदैव अनुमित्युपपत्तेः। इत्थञ्च मृदुमध्यमकठोरधियां मृदुबुद्धिः मध्यमबुद्धिः कठोरबुद्धिः तदाधारेण मृदुबुद्धिः चेत् सूक्ष्मबुद्धिः इत्यर्थः। तत्कृते तु अवयवद्वयमेव अलम्। यद् इत्येवं रूपेण विस्तरसङ्ग्रहाभ्यां विस्तारः अपेक्षितः कठोरधीः चेत्। मध्यमधीः इति चेत् तत्र मध्यमसङ्ग्रहः अपेक्षितः। अवयवत्रयं वा अवयवचतुष्टयं वा भवति चेदपि सः बोधं प्राप्नोति। अतः एवमेव व्यवहारः उपपद्यते इति संख्यायाम् अवयवसंख्यायाम् अनियम एव। नाम वाक्यप्रयोगं पञ्चैव भवितव्यम् इत्यत्र। कुत्र? अनुमितौ। तदपि स्वार्थमेव, परार्थं नास्ति। यतोहि एष एव प्रत्यनुसन्धानं कृत्वा परामर्शादिकं कृत्वा अवजानाति, अन्यथा तत्कृते बोधो न भवति। अतः एवं पञ्चावयवयुक्तः सद्धेतुरेव वन्यनुमापकः। एवम् अवयवपञ्चकयुक्तः सद्धेतुः एव कस्य अनुमापकः? वह्नेः साध्यस्य अनुमापकः। सद्धेतुः भवति। सद्धेतुः इति चेत् तदानीम् असदपि हेतुरस्ति इति ज्ञायते। सद्धेतुः इत्युक्तत्वात् धूमसदृशधूलीपटलात् वन्यनुमितिः न वन्यनुमितिः। कदाचित् धूमः यथा अस्ति तद्वदेव सायं समये गोधूलीलग्नसमये गवां धावनेन धूलीपटलम् उपरि आयाति। तदानीं दूरे विद्यमानः कश्चित् गोसमुदायं द्रष्टुं न शक्नोति, तत्पर्वतात् तत्पार्श्वे अस्ति। तदानीं धूलीपटलमेव उड्डीयमानं पश्यति। धूलीपटलमेव धूमः इति मत्वा तमेव आलोक्य तत्र सः पर्वतः वह्निमान् इत्येवं रूपेण वदति। तदानीं धूलीपटलः यद्यपि हेतु सदृशः दृश्यते परन्तु हेतुर्न। नाम सः
असद्धेतुः असद्धेतु न तो अनुमितिः न जायते। अतः धूमसदृशधूलीपटलात् नाम असद्धेतोः परस्तात् वह्नेः अनुमितिः न भवति। सद्धेतोः परस्तात् वह्नेः अनुमितिः भवति इत्यर्थः। तर्हि असद्धेतुः नाम कः? न सत् असत्। सत् विद्यमानः हेतुः, असत् इति चेत् हेत्वाभासः। हेत्वाभासः नाम हेतुवत् भासते, हेतुवत् भासमानः एव हेत्वाभासः। हेतुर्न परन्तु हेतुवत् भासते। हेतुवत् भासते इति चेत् कोऽर्थः? पञ्चम्यन्ते रूपेण हेतुवाक्यस्य यो नियमोऽस्ति विभक्तिनियमः, तादृशविभक्तिनियमादियोजनेन पर्वतः वह्निमान् धूलिपटलात् धूमपटलात् इति वदति। तेन तु न भवति वह्निः अनुमानं, यतोहि धूलीपटलं पर्वते वह्निसाधने हेतुः न भवितुमर्हति। यतोहि सः सद्धेतुः न, अपि तु हेत्वाभासः, हेतुवत् आभासमानः इत्यर्थः। तादृश हेतुवत् आभासमानाः असद्धेतवः अपि पञ्चसङ्ख्याकाः, नाम हेतुदोषाः इत्यर्थः, दुष्टहेतवः इत्यर्थः। ते दुष्टहेतवः अपि पञ्च भवन्ति इति। दुष्टहेतोः स्वरूपं यदा वयं जानीमः तदानीं प्रतिवादी कदाचित् अनुमानप्रयोगं करोति चेत् तत्र विद्यमान दुष्टहेतोः ज्ञानेन भवता प्रयुक्तः हेतुः असद्धेतुः हेत्वाभासः दोषपूरितः दुष्टः इति निरसनं कर्तुं शक्नोति। अतः दुष्टहेतोः अपि स्वरूपम् अपेक्षितं, तज्ज्ञानमपि अपेक्षितम् इत्येवं रूपेण उपपादयति। यथा हेतुज्ञानमपेक्षितं तथा असद्धेतुज्ञानं हेत्वाभासज्ञानमपि अपेक्षितमेव इति उपपाद्य तत्स्वरूपमपि अत्र एषः उपपादयति। तत् कथम् इति इदानीं वयम् आलोकयामः। अन्ये हेतुवदाभासमानाः हेत्वाभासाः, ये पञ्च अवयवयुक्ताः स्वरूपयुक्ताः पञ्चरूपोपपन्नाः ते हेतवः। तद्भिन्नाः अहेतवः नाम हेतुवदाभासमानाः। अन्ये तु हेतुवदाभासमानाः तर्हि हेत्वाभासाः। ते के? कति हेतुदोषाः, कति दुष्टहेतवः, कति इति चेत् ते पञ्चप्रकाराः। ते च असिद्ध विरुद्ध अनैकान्तिक प्रकरणसम कालात्ययापदिष्टभेदात् पञ्चप्रकाराः। तत्तते सव्यभिचार विरुद्ध सत्प्रतिपक्ष असिद्ध बाधिताः इति वदन्ति। तदेव अत्र असिद्धः किञ्चित् प्रकारम् इतस्ततः कृत्वा उपपादयन्ति। असिद्धः विरुद्धः अनैकान्तिकः एव सव्यभिचारः, प्रकरणसमः एव सत्प्रतिपक्षः, कालात्ययापदिष्टः इति चेत् बाधः इत्येवं रूपेण पञ्चप्रकाराः। तत्र असिद्धिः त्रिविधः एकैकं क्रमशः निरूपयति। असिद्धिः तत्र त्रिविधः असिद्धिः: स्वरूपासिद्धिः, आश्रयासिद्धिः, व्याप्यत्वासिद्धिः। तन्नैयायिकाः अपि वदन्ति स्वरूपमेव न सिद्ध्यति, हेतोः स्वरूपं तत् स्वरूपासिद्धिः। हेतोः किं स्वरूपं? पक्षे सत्त्वं, सपक्षसत्त्वं, विपक्षासत्त्वम् इत्यादिकमेव खलु तस्य स्वरूपं। तदेव न सिद्ध्यति चेत् तदानीं स्वरूपम् असिद्धम्। आश्रयं न सिद्ध्यति, हेतोः आश्रयः पक्षः सः एव न सिद्ध्यति, तदानीम् आश्रयासिद्धिः दोषः।
हेतुः व्याप्यः, व्याप्यस्य व्याप्यत्वं सिद्धं भवितव्यं। व्याप्यत्वं कदा न सिद्ध्यति? यदा उपाधिः भवति तदानीं व्याप्यत्वं न सिद्ध्यति। तदानीं व्याप्यत्वं न सिद्ध्यति चेत् व्याप्यत्वम् अन्यस्मिन् गच्छति, एतस्मिन् न भवति। आर्द्रेन्द्रसंयोगे व्याप्यत्वं गच्छति, तदानीं तु स्वरूपासिद्धे व्याप्यत्वासिद्धिः दोषः। एकैकस्यापि उदाहरणमपि दर्शयति। तत्र असिद्धिस्त्रिविधः, स्वरूपासिद्धः, व्याप्य असिद्धस्त्रिविधः, स्वरूपासिद्धः, आश्रयासिद्धः, व्याप्यत्वासिद्धश्चेति। स्वरूपासिद्धो यथा, तस्य उदाहरणं स्वरूपं न सिद्ध्यति, हेतोः पक्षवृत्तित्वं स्वरूपं न सिद्ध्यति चेत् तदानीं स्वरूपासिद्धिः। किं? यथा अनित्यो जीवः चाक्षुषत्वात् घटवत्। जीवः अनित्यः, जीवः अनित्यः, जीवः पक्षः, तत्र अनित्यत्वं साध्यते। कथं? चाक्षुषत्वात् इत्युच्यते। घटवत् इति उदाहरणं। यथा घटः चाक्षुषः, अतः सः अनित्यः, तद्वत् जीवोऽपि चाक्षुषः, अतः अनित्यः। जीवः किं चाक्षुषः वा? न। जीवे पक्षे चाक्षुषत्वमेव नास्ति। पर्वते धूमः भवति चेदेव खलु पक्षवृत्तित्वं हेतोः। हेतोः किं स्वरूपं? पक्षसत्वं स्वरूपं। पक्षः जीवः, जीवे अनित्य किमस्ति? पक्षे जीवे अनित्यत्वं नास्ति, नित्यत्वमेव वर्तते। तदस्तु हेतुर्नास्ति। किं? चाक्षुषत्वं। पक्षे वृत्तित्वं भवेत् खलु हेतोः स्वरूपं, तन्नास्ति, अतः स्वरूपं न सिद्ध्यति इत्यर्थः। अवगतम्? आश्रयासिद्धस्तु, आश्रयः न सिद्ध्यति, पक्षः न सिद्ध्यति। कुत्र? व्योमारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत्। व्योमारविन्दं, व्योमो नाम आकाशः, आकाशारविन्दं, तत्र सुरभित्वं साध्यते। आकाशारविन्दमेव नास्ति, अरविन्दमस्ति, आकाशो अस्ति, परन्तु आकाशारविन्दो नास्ति, गगनकुसुमं नास्ति इत्यर्थः। गगनकुसुमरूपस्य आश्रयस्यैव असिद्धत्वात् आश्रयासिद्धिः दोषः, पक्षासिद्धिः इत्यर्थः। स्वरूपासिद्धिः नाम हेत्वसिद्धिः इत्यर्थः। पक्षासिद्धिः, आश्रयासिद्धिः नाम पक्षासिद्धिः इत्यर्थः। एवं व्याप्यत्वासिद्धिः। व्योमारविन्दमाश्रयः स च असिद्धः नास्त्येव, स च असिद्धः इत्येतत् सः नास्ति इत्यर्थः। व्याप्यत्वासिद्धो यथा, व्याप्यत्वासिद्धो द्विविधः। एको व्याप्तिग्राहकप्रमाणाभावात्, अपरस्तु उपाधिसद्भावात्। उपाधिसद्भावादपि व्याप्ति, तत्र व्याप्तिः न सिद्धा भवति, अतः व्याप्यत्वं न सिद्ध्यति। उपाधिः पर्वतः धूमवान् वह्नेः, पर्वतः वह्निमान् धूमात्, न पर्वतः धूमवान् वह्नेः इत्युच्यते। तदानीम् आर्द्रेन्द्रसंयोगः उपाधिः। उपाधिसद्भावात् तत्र व्याप्यत्वं न सिद्ध्यति, अतः व्याप्यत्वासिद्धिः। सोपाधिको हेतुः व्याप्यत्वासिद्धः इत्येवं रूपेण उपपादयति खलु। अत्र इदं व्याप्यत्वासिद्धिरूपं दोषं द्विधा विभज्य दर्शयति। किमिति? उपाधिसद्भावादिति एकः, अपरस्तु एकः प्रथमस्तु व्याप्तिग्राहकप्रमाणाभावः। व्याप्तिः ग्राह्या नाम अस्माभिः ज्ञाने गृहीतव्या, तदर्थं प्रमाणमेव नोपलभ्यते। उदाहरणं दर्शयति। आद्यो यथा यत् सत् तत् क्षणिकं, यत् सत् तत् क्षणिकं, क्षणिकत्व सत्वयोः व्याप्तिग्राहकप्रमाण असिद्धेः। बौद्धाः वदन्ति यद्वर्तते तत् क्षणिकं, सर्वं क्षणिकं, सर्वं क्षणिकं चेत् इदमस्ति खलु अत्र इति तदपि क्षणिकं। किमर्थं चेत् एकक्षणानन्तरं तदेव अत्र न भवति। कथम् इति चेत् इदानीम् अत्र पुस्तकमस्ति,
एकघण्टानन्तरम् अथवा श्वः ह्यः यत् दृष्टं पुस्तकं तदेव इदं न भवति। तत्र कश्चन अवयवस्य उपचयापचयो भवति। किञ्चित् कीर्णं भवति, केचन अणवः पतिताः भवन्ति, केचन योजिताः भवेयुः। अतः स एव नास्ति। किञ्च तत्कालावच्छिन्नं तद्देशावच्छिन्नं तत्, एतत्कालावच्छिन्नं एतद्देशावच्छिन्नमिदम्। अतः अनयोर्मध्ये भेदोऽस्ति। कदाचित् देशेन एकं भवति चेदपि कालेन भिन्नं भवति। अतः सर्वमपि क्षणवृत्ति एव, क्षणिकमेव। यत् सत् तत् क्षणिकम् इति तत्र उच्यते। क्षणिकत्वसत्त्वयोः व्याप्तिग्रह क्षणिकं यत्र यत्र क्षणिकत्वं तत्र तत्र सत्त्वम्, अथवा यत्र यत्र सत्त्वं तत्र तत्र क्षणिकत्वं। यथा इति दृष्टान्तो न लभ्यते। किमपि वक्तव्यं खलु। यत्र यत्र सत्त्वं तत्र तत्र क्षणिकत्वम् इति वक्तव्यं। तत्र किमपि दृष्टान्तादिकं प्रमाणमेव नोपलभ्यते। अतः व्याप्तिग्रहणं तदानीमेव भवति यदा प्रमाणम् उपलभ्यते। यथा यत्र यत्र धूमः तत्र तत्र वह्निः, यथा महानसम् इति दृष्टान्तो लभ्यते। दृष्टान्तः एव प्रमाणं। प्रमाणमेव नास्ति चेत् तदानीं प्रमाणासिद्धिः। व्याप्तिग्राहकप्रमाण असिद्धेः असिद्ध्या व्याप्यत्वं न सिद्ध्यति। द्वितीयम् उपाधिना व्याप्यत्वं न सिद्ध्यति। तत्कृते एकम् अपरम् उदाहरणं दर्शयति। अग्निशोमीया हिंसा, अग्निशोमीया हिंसा अधर्मसाधिका हिंसात्वात् क्रतुबाह्यहिंसावत् अत्र निषिद्धत्व उपाधिः। अग्निशोमः यागः। अग्निशोमीययागे पशुयागः भवति अङ्गरूपेण। तदानीं पशोः प्राणविशसनं क्रियते। तत्र वपारूपम् अङ्गम् उपादाय तस्य हवनं हविर्रूपेण तत्र समर्पणं क्रियते, अर्पणं क्रियते। तदानीम् अग्निशोमार्थं गोः प्राणविशसनं क्रियते, तत्तु हिंसा एव। तदानीं वदति न तत्तु यज्ञीयहिंसा। सा यज्ञीयहिंसा हिंसा न भवति इति चिन्तयति चेत् तदानीं वक्ति अग्निशोमीया हिंसा अधर्मसाधिका। कुतः हिंसात्वात्। यत्र यत्र हिंसात्वं तत्र तत्र अधर्मसाधकत्वम्। अहं कस्यापि हिंसां करोमि चेत् तस्मात् अधर्मः एव भवति। अतः यत्र यत्र हिंसात्वं तत्र तत्र अधर्मसाधकत्वम् इत्येवं रूपेण व्याप्ते। कुत्र दृष्टान्तः? क्रतुबाह्यहिंसा। क्रतुभिन्नहिंसायां तत्र अधर्मसाधकत्वम् अस्त्येव। दृष्टान्तोऽपि लभ्यते इति उच्यते चेत् तदानीं अत्र निषिद्धत्वम् उपाधिः। पश्यतु, अग्निशोमीया हिंसा तत्र निषिद्धत्वं, निषेधः वर्तते। नाम अग्निशोमीयहिंसा अधर्मं न साधयति। किमर्थम् अधर्मं न साधयति इति चेत् सा यज्ञीया हिंसा, यज्ञसम्बन्धी हिंसा। यज्ञसम्बन्धी हिंसायां तत्र अधर्मसाधकत्वं न भवति। तदानीं तत्र निषिद्धत्वम् उपाधिः। अतः हिंसात्वहेतुः सोपाधिको भवति। यत्र यत्र निषिद्धत्वं तत्र तत्रैव अधर्मसाधकत्वम्। निषेधः यत्र अस्ति तत्रैव हिंसा क्रियते चेत् अधर्मसाधकत्वम्। क्रतुबाह्यहिंसायां निषेधो अस्ति, अतः अधर्मसाधकत्वं।
क्रतुहिंसायां निषेधो नास्ति, अतः अधर्मसाधकत्वं नास्ति। अन्यथा पशुयागमेव कर्तुं न प्रभवन्ति, न कर्तव्यम् इति भवति। काम्यकर्मरूपेणापि पशुयागादिकं स्वार्थदृष्ट्या न कर्तव्यं, परार्थदृष्ट्या कर्तुमर्हति। क्रतुहिंसा भिन्नस्थले एव अधर्मसाधकत्वं। तदानीं पश्यतु, निषिद्धत्वं तत्र मध्ये यथा तत्र आर्द्रेन्दनसंयोगः उपाधिः, तथा अत्र निषिद्धत्वम् उपाधिः। यत्र यत्र निषिद्धत्वं तत्र तत्र हिंसात्वम् इत्येवं रूपेण तत्र निषिद्धत्वम् उपाधिरूपेण आयाति। तदानीं सोपाधिको भवति हेतुः। कः? हिंसात्वरूपहेतुः। अतः सोपाधिकाः हेतुः व्याप्यत्वं, व्याप्यत्व असिद्धः भवति। नाम सः हेतुं न साधयति इत्यर्थः इति। साध्य विपरीत व्याप्तो हेतुः विरुद्धः असिद्धिः अभूत्। असिद्ध विरुद्ध अनैकान्तिका इत्येवं रूपेण वदति खलु। अतः द्वितीयः विरुद्धः। विरुद्धः कः इति चेत् साध्य विपरीत व्याप्तः। साध्येन व्याप्तो नास्ति, साध्य विपरीतेन। साध्य विपरीतः कः? साध्य अभावः। साध्येन सह न व्याप्तः, अपि तु साध्य अभावेन सह व्याप्तः। तदानीं सः विरुद्धः भवति। तत्कृते अत्र उदाहरणं ददाति। प्रकृतिर्नित्या कृतकत्वात् कालवत्। प्रकृतिः पक्षः, नित्यत्वं साध्यते, कृतकत्वं हेतुः, कालः दृष्टान्तः। अत्र पश्यतु, प्रकृतिः प्रधानं, सा नित्या इत्युच्यते। कुतः? कृतकत्वादिति। यत्र यत्र कृतकत्वं तत्र तत्र नित्यत्वं भवति वा? न भवति। अपि तु यत्र यत्र कृतकत्वं तत्र तत्र अनित्यत्वं भवति, नाम नित्यत्वाभावः भवति। कृतकत्वहेतुः नित्यत्वेन सह न व्याप्तः, अपि तु अनित्यत्वेन सह व्याप्तः, साध्य अभावेन सह व्याप्तः। तदेव अत्र उक्तं, साध्य अभावव्याप्तः यः स एव विरुद्धः। सद्विविधः सव्यभिचार एव अनैकान्तिकः। कृतकत्वहेतुः साध्य अभावेन सह व्याप्तः, साध्येन सह व्याप्तः नास्ति। अग्रे अनैकान्तिकः। अनैकान्तिकः कः? सव्यभिचारः एव अनैकान्तिकः। व्यभिचारदोषग्रस्तः एव सव्यभिचारः। को नाम व्यभिचारः? साधारणव्यभिचारः, असाधारणव्यभिचारः इति द्विविधः वर्तते। न अनैकान्तिकः इति शब्दः। एकः अन्तः एकान्तः, न एकान्तः अनैकान्तः। अनैकान्तः एव अनैकान्तिकः। यस्य एको अन्तो न भवति, बहवः अन्ताः भवन्ति, व्यभिचारी इत्यर्थः। साध्येन सह वदति, साध्येन सह, साध्यः हेतुः साध्येन सह भवति। यथा साध्येन सह वर्तते तथा अन्येन सह अपि भवति। तदानीं व्यभिचरितः हेतुः इत्यर्थः। साधारणव्यभिचारः, असाधारणव्यभिचारः इति द्विविधः। तत्र तु नैयायिकाः साधारणव्यभिचारः, असाधारणव्यभिचारः, अनुपसंहारिव्यभिचारः इत्येवं रूपेणापि त्रिविधं वदन्ति। अत्र तु द्वैविध्यमेव सिद्धान्ते अङ्गीकृतं। साधारण असाधारणश्चेति पक्ष सपक्ष विपक्ष वृत्तिः साधारण अनैकान्तिकः। पक्षे अस्ति पक्षसत्वं स्वरूपं, सपक्षे अस्ति सपक्षसत्वमपि स्वरूपं। पक्षे यथा सपक्षे वर्तते तथा विपक्षे अपि भवति चेत्, विपक्ष असत्वं भवितव्यं, विपक्षे अपि भवति चेत् साधारण अनैकान्तिकः, साधारणव्यभिचारः। नाम कोऽर्थः? साध्यः यत्र पक्षे अस्ति तेन सह अपि वर्तते, साध्यः यत्र अन्यत्र अस्ति सपक्षे दृष्टान्ते तत्रापि अस्ति, एवं साध्यः यत्र न भवेत् तत्रापि अस्ति हेतुः। तदानीं विपक्षसत्वं।
पक्ष सपक्ष विपक्ष वृत्तित्वम् आयाति चेत् साधारणव्यभिचारः। यत् वस्तुतः हेतोः स्वरूपे पक्ष सपक्ष पक्षवृत्तित्वं सपक्षवृत्तित्वम् एवं विपक्ष अवृत्तित्वं स्यात्। कथं? शब्दो नित्यः प्रमेयत्वात् कालवत्। यथा शब्दः पक्षः, नित्यत्वं साध्यं, प्रमेयत्वं हेतुः, कालः दृष्टान्तः। यत्र यत्र प्रमेयत्वं तत्र तत्र नित्यत्वं। यथा कालः, काले प्रमेयत्वमस्ति तत्र नित्यत्वमपि अस्ति इति एकं दृष्टान्तं दर्शयति। अत्र पक्षः कः? शब्दः। तत्र नित्यत्वं साध्यते। हेतुः कः? हेतुः प्रमेयत्वं। प्रमेयत्वं हेतुः पक्षे अस्ति वा? काले अस्ति। पक्षे अस्ति वा? पक्षः कः? पक्षः शब्दः। शब्दः तत्र अस्ति खलु प्रमेयत्वं। शब्दोऽपि नित्यः। शब्दोऽपि प्रमेयः खलु, प्रमातुं योग्यः प्रमेयः। अतः प्रमेयत्वं तत्र अस्ति। पक्षसत्त्वमागतं। सपक्षः कः? साध्यः यत्र निश्चितः सः सपक्षः। साध्यः कः? नित्यत्वं। नित्यत्वं कुत्र निश्चितं? काले निश्चितं, आकाशे निश्चितं, आत्मनि निश्चितं। तत्र प्रमेय हेतुः अस्ति वा न वा? अस्ति। नाम सपक्षेपि अस्ति। यत्र प्रमेयत्वं निश्चितम् आत्मनि तत्र प्रमेयत्वरूपहेतुः अस्ति, अतः सपक्षसत्त्वमपि आगतम्। इदानीं विपक्षः कः? जीवः। पक्षः कः अस्ति यत्र? पक्षः शब्दः। पक्षः शब्दः। विपक्षः कः? साध्य अभावः यत्र निश्चितः सः विपक्षः। साध्यः कः अत्र? नित्यत्वं। साध्याभावः नाम नित्यत्वाभावः नाम अनित्यत्वम्। अनित्यत्वं कुत्र निश्चितं? सर्वेषु पदार्थेषु नाम घटादिषु। तत्र अनित्यत्वं निश्चितं खलु। तत्र हेतुः अस्ति वा? नास्ति। हेतुः प्रमेयत्वम् अस्ति खलु तत्रापि, तदपि प्रमेयमेव खलु। विपक्षे न भवेत्, विपक्षसत्त्वम् आगतं। पक्षसत्त्वमस्ति, सपक्षसत्त्वमपि अस्ति। पक्षे शब्देपि वर्तते प्रमेयत्वं, सपक्षे यत्र नित्यत्वं निश्चितम् आत्मनि तत्रापि प्रमेयत्वमस्ति, अतः सपक्षसत्त्वम् आगतं। विपक्षः घटः साध्याभावः नित्यत्वाभावः निश्चितः, तत्रापि प्रमेयत्वरूपहेतुः अस्ति, अतः विपक्षेपि वर्तते इति कृत्वा विपक्षसत्त्वम् आगतं। पक्षसत्त्वं सपक्षसत्त्वं विपक्षसत्त्वम् इति त्रयमपि अत्र वर्तते इति कृत्वा हेतुः प्रमेयत्वं साधारणरूप अनैकान्तिकः इत्यर्थः। स्पष्टं खलु? असाधारणस्तु सपक्षविपक्षव्यावृत्तः। यः सपक्षेपि नास्ति विपक्षेपि नास्ति सः असाधारणः। पश्यतु, विपक्षे न भवेत् सपक्षे भवेत्। पूर्वं सपक्षेपि अस्ति विपक्षेपि आसीत्। इदानीं किमुच्यते? विपक्षे नास्ति सपक्षेपि नास्ति। समझ में आया? सपक्षेपि नाम विपक्षावृत्तित्वं तु स्वरूपं, तत् किं वक्तव्यं? सपक्षेपि नास्ति चेत् तत् असाधारणं। नाम असाधारणव्यभिचारः चेत् व्यभिचारे एव अधिकः दोषः। नाम कोऽर्थः? पत्न्या सह भवेत्, पत्नी नास्ति चेत् तत्र न भवेत्, वर्तते चेत् साधारणव्यभिचारः। पतिर्नास्ति अन्येन पतिना सह अस्ति चेत् असाधारणव्यभिचारः। लोकेपि एवमस्ति खलु। एवमत्रापि पक्षसत्त्वं भवेत्, पक्षे पतिना सह भवेत्, तदेव नास्ति चेत् तदानीम् असाधारणव्यभिचारः। यथा भूर्नित्या गन्धवत्वात् व्योमवत् इति। भूः पक्षः, नित्यत्वं साध्यं, गन्धवत्वं हेतुः। भूमौ गन्धवत्वहेतुना नित्यत्वं साध्यते, भवितुं नार्हति, असद्धेतुः। कथम् असद्धेतुः? अनैकान्तिकव्यभिचारः, असाधारण अनैकान्तिकः सः।
कथम् इति दर्शयति कथं तत्र दृष्टान्तः व्योमः उच्यते व्योमो नाम आकाशः पश्यन्तु अत्र भूः पक्षः तत्र नित्यत्वं साध्यते गन्धः हेतुः अत्र पक्षः कः भूः तत्र नित्यत्वं साध्यं हेतुः कः गन्धवत्वं गन्धः गन्धः पक्षे अस्ति वा अस्ति अस्ति खलु गन्धः अस्ति अतः पक्षवृत्तित्वम् आगतं सपक्षः कः सपक्षः कः यत्र साध्यः निश्चितः सः सपक्षः साध्यः कः अत्र नित्यत्वं कुत्र निश्चितम् आकाशे आत्मनि निश्चितं तत् हेतुरस्ति वा सपक्षे नास्ति हो गया विपक्षः कः निश्चित साध्याभाववान् नित्यत्वाभावः यत्र निश्चितः घटः नित्यत्वाभावः यत्र निश्चितः सः घटः घटे गन्धः अस्ति वा अस्ति पश्यतु विपक्षे न भवेत् तत्र अस्ति सपक्षे भवेत् तत्र नास्ति तदानीं सपक्ष विपक्षवृत्तित्वम् इति आयाति चेत् तदानीम् असाधारणः असाधारण अनैकान्तिकः सपक्षेपि नास्ति विपक्षेपि नास्ति सपक्षविपक्षव्यावृत्तः इत्यर्थः सपक्षे भवेत् तत्र नास्ति विपक्षे न भवेत् तत्र अस्ति तत्र प्रकरणसमः यत्र प्रकरणं समं भवति पक्षद्वयं समानं प्रतिपक्षः एवं प्रतिपक्षः उभयमपि समानं भवति येषोपि पक्षसाध्यहेतून् वदति उदाहरणमपि दर्शयति सोऽपि एतद्विरुद्धरूपेण साध्यं स्वीकृत्य तत्कृते हेतुं निरूपयति उदाहरणमपि दर्शयति तदानीं प्रकरणं समं भवति तदानीं सत्प्रतिपक्षः दोषः सन् प्रतिपक्षः यस्य सः सन् प्रकरणं समरूपेण यस्य अन्यत् प्रकरणं समरूपेण भवति चेत् दोषः नाम स्वयं किं भवति स्वस्य पक्षः परपक्षे सति दुर्बलः भवति इत्यर्थः यद् स्वपक्षे सति परपक्षः अपि अस्मदपेक्षया दुर्बलो भवति तत्कृते वयं प्रतिपक्षाः अस्मत्कृते सः प्रतिपक्षः इत्यर्थः उदाहरणं दर्शयति प्रकरणसमस्तु साध्य विपरीतसाधकहेत्वन्तरं साध्यः साध्यस्य विपरीतं नाम साध्याभावः तत्साधयितुं सः हेत्वन्तरं प्रयुङ्क्ते तदानीं सत्प्रतिपक्षः ईश्वरो नित्यः अनित्यधर्मरहितत्वात् ईश्वरो न नित्यः नित्यधर्मरहितत्वात् अयमेव सत्प्रतिपक्षः ईश्वरः पक्षः उभयत्रापि सः एकः नित्यधर्मत्वं साधयति अपरः अनित्यधर्मत्वं साधयति पश्यतु साध्यः साध्य अभावः साध्यते एकत्र पश्यतु साध्यविपरीतसाध्यः साधनं तत्र हेत्वन्तरम् अत्र हेतुः अनित्यधर्म एकत्र नित्यत्वं साध्यते अपरत्र अनित्यत्वं साध्यते साध्यविपरीतम् अभूत् अनित्यत्वस्य कृते नित्यत्वं विपरीतं नित्यत्वस्य कृते अनित्यत्वं विपरीतं हेत्वन्तरम् एकत्र अनित्यधर्मरहितत्वं हेतुः अपरत्र नित्यधर्मरहितत्वं हेतुः ईश्वरः नित्यः अनित्यधर्मरहितत्वात् तत्र अनित्यधर्मः नास्ति अतः ईश्वरः नित्यः ईश्वरः नित्यः न नित्यः अनित्यः कुतः इति चेत् नित्यधर्मो नास्ति तस्मिन् नित्यः इति भवितुं केचन धर्माः भवेयुः नाम कोऽर्थः कालत्रयवर्तित्वम् इति सः धर्मः नास्ति अवयवः न भवेत् अवयवो भवति चेत् अवयवविश्लेषणेन नाशो भवति सः धर्मः नित्यधर्मः नित्यधर्मरहितत्वात् तत् अनित्यम्
इत्येवं रूपेण न नित्यः अनित्यम् इति साधयति। अतः तदानीं नित्यधर्मरहितत्वरूपहेत्वन्तरेण ईश्वरः नित्यः इति साधयितुं न शक्नोति। अनित्यधर्मरहितत्वम् इत्याकारक हेत्वन्तरस्य विद्यमानत्वात् ईश्वरः न नित्यः इत्येतत् परपक्षी न साधयितुं शक्नोति। अतः परस्परं दोषः। भवदीयः हेतुः मत्कृते दुष्टः, मदीयः हेतुः भवत्कृते दुष्टः इति। यस्य हेतोः साध्याभाववान् पक्षः सः कालात्ययापदिष्टः। यस्य हेतोः साध्याभावं बाधः पूर्वमेव अस्माभिः आलोकितः। प्रमाणान्तरेण पक्षे निश्चितः सः बाधितः भवति। प्रत्यक्षेणैव प्रमाणेन पक्षे वह्नौ उष्णत्वं सिद्धं, तर्हि वह्निः अनुष्णः इति कथं साधयितुं शक्नोति? अग्निः अनुष्णः पदार्थत्वात् जलवत्। ಏನಾಯಿತು? अग्निः अनुष्णः पदार्थत्वात् जलवत्। जलं दृष्टान्तः, पदार्थत्वं हेतुः, अग्निः पक्षः, तत्र अनुष्णत्वं साध्यते। अग्नौ अनुष्णत्वं साधयितुं शक्यते वा? न, अनुष्णत्वं जले सिद्धम्। अयञ्च प्रत्यक्षेणैव प्रमाणेन पूर्वमेव वह्नौ उष्णत्वस्य सिद्धत्वात् तद् अस्मत्कृते बाधितो भवति इत्यर्थः। अन्येन प्रमाणेन प्रबलप्रमाणेन सिद्धत्वात् इत्यर्थः इति। एवं रूपेण यथा हेतवः तथा पञ्च हेत्वाभासाः अपि भवन्ति, हेतुवत् आभासमानाः अपि भवन्ति इत्यर्थः। अस्तु, एतावत्पर्यन्तं पङ्क्तिपारायणं कृत्वा गच्छन्तु। श्वः एतदवतारमपि पूरयितुं शक्नुमः, अथवा रात्रौ आगच्छन्ति चेत् तदानीमपि भविष्यति। नववादने